नमो नमः। केंद्रीय संस्कृत विश्वविद्यालयः तस्य एषः संस्कृत भाषा दक्षता पाठ्यक्रमवर्गः। अत्र भवतां सर्वेषां हार्दं स्वागतम्। संस्कृत भाषा दक्षता पाठ्यक्रमः व्यवहारप्रदीपः पुस्तकम्। तस्य पुस्तकस्य प्रथमः स्तबकः षष्ठः पाठः हलन्त नपुंसकलिङ्गाः शब्दाः पाठ्यबिन्दुः अस्ति। वयम् एतस्य पाठस्य प्रारम्भिकम् अभ्यासं कृतवन्तः। हलन्त नपुंसकलिङ्गाः शब्दाः पञ्च हलन्त नपुंसकलिङ्ग शब्दान् कः वदति? केऽपि पञ्च नपुंसकलिङ्ग हलन्त नपुंसकलिङ्ग शब्दाः कः वदति? अहं वदामि वा? अश्विनी अश्विनी महोदय वदतु। अहं वदामि वा? आमां वदतु। जगत् हृत् कर्मण धनुष तपस्। सुन्दरं, बहु उत्तमम्। एकस्य शब्दस्य रूपाणि कः वदति? एकस्य हलन्त शब्दस्य रूपाणि वदामि। आम्, रमेश महोदय स्वागतम्। मनः, मनसि, मनांसि। सुन्दरम्। मनः, मनसि, मनांसि। मनः अत्र प्रातिपदिकं किम्? मनस्। मनस्। किमन्तं प्रातिपदिकम्? सकारं। सुन्दरम्। हलन्त शब्देषु किं किं शब्दाः सन्ति? अन्तिमम् अक्षरं किं किं भवति? हलन्त शब्दान् दकारान्तः, नकारान्तः, सर्वप्रथमं षकारान्तः, तकारान्त, दकारान्त, दकारान्त, नकारान्त, सकारान्त। सकारान्त षकारान्त, प्रथमं ष, कोण? षट्को, मूर्धन्य षकारान्त, अनन्तरं दन्त्य षकारान्त। अधुना तकारान्त नपुंसकलिङ्ग पञ्च शब्दाः शब्दान् कः वदति? कः वक्तुं शक्नोति? अहं वदामि महोदय। आम्, वदतु। प्राप्ति। तकारान्तः शब्दः जगत्, जगत्, जगति, जगन्ति। बृहत्, बृहत्,
बृहति बृहन्ति महत् महत् महती महन्ति शकृत् शकृत् शकृती शकृन्ति दिव्यत् दिव्यत् दिव्यति दिव्यन्ति सुंदर, बहु उत्तम। शकृत शब्दः दिव्यतः द्वौ अपरिचितौ शब्दौ। दिव्यत् शब्दस्य कः अर्थः? प्रकाशित होता हुआ। प्रकाशित होता हुआ। सुंदर। प्रकाशित होता हुआ। हाँ, हम शत्रु प्रत्यय पढ़ा था, गच्छत, गच्छन् गच्छन्तौ गच्छन्त, तस्य एव एतत् नपुंसकलिंगे रूपम्। दिव्यत् इति नपुंसकलिंगे रूपं कस्य? दिव्यन् दिव्यन्तौ तः। पुल्लिंगे दिव्यन्। शकृत शकृत शब्द से कः अर्थः? शकृत पक्षी की विष्टा। विष्टा मलं। समीचीनम्। इतोपि तकारान्त, इतोपि किमन्तः शब्दः? दकारान्तः। दकारान्त शब्दस्य रूपं शब्दं कः वदति? दकारान्तः शब्दः। अस्ति वा? नपुंसकलिंगे श्वेता महोदय। ऋत् ऋत् शब्दस्य प्रथमा ऋत् ऋदि ऋन्धि। सुन्दरम्। ऋत् ऋदि ऋन्धि। ऋदि इत्युक्ते किम्? हृदयं। द्वौ हृदय हृदय हृदयौ। द्वे हृदये। हृदयं हृदये हृदयानि। द्वे हृदये। ऋत् इत्युक्ते हृदयं। ऋदि इत्युक्ते हृदये। रुन्धि इत्युक्ते हृदयानि। यदि वयं सरल भाषया वक्तुम् इच्छामः, मम हृदयं, किञ्चित् कोड् वर्ड् मध्ये वक्तव्यं, गोपनीयवार्ता, मम हृत् हृत् हृदयं। हृदि रुन्धि हृदि हृदये रुन्धि हृदयानि। हृदयानि। अस्माकं हृदयानि। अस्माकं रुन्धि। समीचीनम्। अग्रे नकारान्त शब्दाः। पञ्च नकारान्त शब्दान् कः वक्तुं शक्नोति? अपर्णा महोदय। शर्मन् शर्म शर्मणि शर्माणि। नामन् नाम नामनि नामानि। धामन् धाम धामनि धामानि। वर्मन् वर्म वर्मणि वर्माणि। सुन्दर। इतोपि एकं, चत्वारि अभवन्। वेश्मन् वेश्मन् वेश्म वेश्मनि वेश्मानि। समीचीनं। वेश्म वेश्मनि वेश्मानि। हाँ, वेश्म शब्दस्य कः अर्थः? गृहं। गृहं। वेश्म इत्युक्ते गृहं। वेश्मनि इत्युक्ते गृहे। वेश्मानि इत्युक्ते गृहाणि। समीचीनं। वेश्म वेश्मनि वेश्मानि। इतोपि शर्मन् शब्दस्य कः अर्थः? सुख शर्मन् सुख सुखं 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 दुःखं न। सुखे सुखानि। सुखानि। वेश्मन् सद्मन्। सद्म शब्द से कह अर्थ? गृहं। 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 जहां पर सदमा नहीं लग सकता,
अपना हो तो, दूसरों के देखेंगे तो सदमा लग सकता है। एवं वा? अच्छा ठीक है। हाँ अस्तु अधुना मूर्धन्य शकारान्तानि शब्दा शकारान्तानि प्रातिपदिकानि कानि? हविष हाँ हविष। कः अर्थः हविष शब्दस्य? यज्ञ में डालते हैं वो समिध। हविष मतलब सामग्री। समिध मतलब जो लकड़ी रखते हैं हवन में, काष्ठ जो होते हैं उसको समिध बोलते हैं। और कुछ द्रव पदार्थ डाले जाते हैं, कुछ जड़ी बूटियों का चूर्ण वगैरह होता है, उनको हविष बोलते हैं। मीठा चावल वगैरह भी या पायस खीर वगैरह की जो आहुति दी जाती है वो सब हविष में आता है। हवि ही मूल प्रकार से सामान्य जो याग होते हैं उसमें 4 प्रकार की हवि ही होती है। सबसे पहली होती है वातावरण शुद्धि करने वाली, वातावरण को अशुद्धि से बचाकर शुद्ध करने वाली। दूसरे होते हैं सुगंध कारक। एक होता है वातावरण को करने वाले, जिनके जलाने से वातावरण शुद्ध होता है, पॉल्यूशन कम होता है, कुछ द्रव्य ऐसे हैं। दूसरे होते हैं उसके साथ साथ सुगंध करने वाले, चंदन वगैरह। तीसरी होती है आरोग्यदायक। बहुत सारे रोग होते हैं, उनको नष्ट करने का सामर्थ्य कई सारी जड़ी बूटियों में होता है, वो आरोग्य रोग नाशक कह सकते हैं। और चौथी होती है मधुर पदार्थ, पुष्टि कारक कहते हैं। तो इन 4 प्रकार के पदार्थों का मिश्रण है और हवन में डाली जाती है ये। बाकी अलग अलग याग के अलग अलग सामग्री होती है। गाय का घी और ये सामग्री मुख्य होती है। और से वृक्षों की उसमें काष्ठ अथवा समिधाएं होती है। जलाने पर कोयला नहीं बनता, सीधी राख बनती है, तो पॉल्यूशन नहीं करते हैं, प्रदूषण करते हैं। तो ये जो है जलाने पर, अभी हम हवन में डाली हुई चीजें कभी कभी हमें लगता है कि नष्ट हो जाती ना, जलाने से क्या जलाते हैं इतनी सारी कीमती चीजें, इससे अच्छा हम किसी को खिला दे। ऐसा भी एक प्रश्न आता है, आ सकता है ना प्रश्न, है ना? हाँ, तो इस प्रश्न का समाधान है कि हवन में डाली हुई चीजें नष्ट हो जरूरी नहीं है। अग्नि में डाली हुई चीज, अग्नि में डालने पर चीज का सामर्थ्य क्या होता है, एक बार एक छोटा सा उदाहरण आपके सामने रख रहा, विषयांतर हो जाएगा पर फिर भी रखता हूं। हम इतने सारे लोग, इनमें से एक व्यक्ति एक चुटकी मिर्च मुंह में दबा ले। मैं यदि इतनी सी मिर्च लेके मुंह में रख लेता हूं, क्या होगा? किस किस को आप में से मैंने खाई है? किसी को भी बताए बिना रख रहा हूं, चुपचाप, कोई पता भी नहीं मैंने रखी। किस किस को पता चलेगा? बहुत पास में बैठा होगा तो शायद मुझे खांसी आएगी, ये तो पता चलेगा, है ना? ठीक है। अभी इतने ही लोग हम एक रूम में बैठे और मैंने वो मिर्च उड़ा दी, ऐसे मुंह में नहीं डाली, हवा में उड़ा दी, पंखा चालू है उड़ा दी। अब किस किस को पता चलेगा? सबको, सभी लोगों को पता चलेगा। रूम में बैठे हो सबको पता चलेगा, लेकिन रूम से बाहर लोगों को पता नहीं चलेगा। क्या? नहीं। अभी हमारे पास के रूम में भी 20 लोग बैठे, दूसरे तीसरे रूम में भी 15-20 लोग बैठे, और हमारे रूम में हम एक कुंड में अग्नि जलाई है और उस अग्नि में वही मिर्च, जितनी मिर्च मुंह में रखी थी वही हवा में, उतनी ही मिर्च में उस अग्नि में डालता हूँ। अब किस किस को पता चलेगा? सबको पता चलेगा। क्यों पता चलेगा? मिर्च तो जली है, पता क्यों चलेगा? उसका स्मेल जाएगा सबको। मिर्च जितनी मुंह में रखी थी, पानी उसके गुणों को उतना ही फैलाता जितना एक मुख की आकृति जिस द्रव्य जिस पदार्थ में रखा है। हवा उससे ज्यादा फैलाती है, उसी मिर्च को थोड़ा सा और ज्यादा दूरी तक फैलाती है, और उतनी ही मिर्च अग्नि और सूक्ष्म करके और दूर दूर तक फैलाती है। तो एक सामान्य एक सिद्धांत है हवन का, और भी दूसरी चीजें हो सकती हैं, उसके ऊपर अलग विषय हो सकता है, स्वाध्याय की जरूरत है। तो ये केवल आपको हवन के बारे में सामान्य जानकारी, प्रसंग निकला समिधा और हविष का, तो रखी है आपके सामने। बाकी आप लोग स्वाध्याय चिंतन मनन करके उसके बारे में आगे क्या क्या तथ्य है
समझ सकते हैं, समझने का प्रयास कर सकते हैं। ठीक, तो इस 4 प्रकार द्रव्य उसमें डाले जाते हैं, रोगनाशक, सुगंधकारक, पुष्टिकारक और मधुर। ये 4 प्रकार के पदार्थ उसमें डाले जाते हैं। उन 4 प्रकार के पदार्थों के मिश्रण को हविष बोलते हैं। क्या बोलते हैं? हविष। और उसमें जो काष्ठ उपयोग होती है, लकड़ियां जो उपयोग में आती है, लकड़ियों को कहते हैं समीध। और तीसरी चीज होती है गाय का घी, शुद्ध देसी गाय का शुद्ध घी। घी को भी जब अग्नि में डालते हैं उसके गुण कई गुना बढ़ जाते हैं। ठीक, तो उस तरह से ये होता है। घी खाने में भी उपयोग किया जाता है, घी समय आने पर हवन में भी उपयोग किया जाता है। केवल खाने से भी सारा काम नहीं होता, और केवल अग्नि में डालने से भी सभी काम नहीं होते। दोनों का अपना अपना एक अलग महत्व है, पर ये अपनी अपनी समझ के ऊपर निर्भर करता है आपको क्या कार्य करना है, कैसे करना है। ठीक है, तो अब इस पाठ की ओर आते हैं। हलंत शब्दानां पाठः सकारांत हलंत शब्दाः। नपुंसकलिंग हलंत शब्दाः। हविष इतोपि कः शब्दः? वपुष, वपुष, वपुष। धनुष, इतोपि आयुष, आयुष, चक्षुष, धनुष। चक्षुष, चक्षुष शब्द से रूपाणि कः वदति? चक्षुः, चक्षुषी, चक्षुंसि, सुंदरम। आयुष आयुः, आयुः, आयुषी, आयुषि, आयुषि। अनुस्वार आयुषि। समीचीनम्। आयुषि। हविष, हाँ, हविष, धनुष, चक्षुष एते मूर्धन्य सकारांत शब्दाः। समीचीनम्। अन्ते अस्ति सकारांत अन्त्य। संस्कृत शब्दे सकारः। सकारांत शब्दाः के 5 अथवा 7 शब्दाः? पयश, पयस, पयस, मन, मनस, तपस, तपस, यशस, सरस, सरस, व समीचीनं, सुन्दरं। वयस। तपस् शब्दस्य कः अर्थः? तपस् किं? तपः, तपः, तपः। समीचीनं। यशस् इत्युक्ते किम्? यश, यश, कीर्ति, यशः, कीर्ति। यश इति सकारान्त शब्दः, तपस् इत्युक्ते सकारान्त शब्दः। अग्रे अस्ति मनस्, मनः इत्युक्ते किम्? मन, मन अस्ति सर्वेषां समीपे मन? आम् अथवा न? आम् आम्, कुत्र अस्ति? सर्वत्र न दृश्यते, केवलं सर्वत्र, अनुभवं भवति। ओ, तर्हि किं प्रमाणम्, अस्ति अथवा न? सर्वत्र अस्ति। संस्कृत अध्ययने अस्ति वा? आम्, अत्र संस्कृतवर्गे अस्ति। तर्हि वदन्तु, मनः अत्र अस्ति, किमर्थम् अन्यत्र? समीचीनं। मनः, तर्हि एवम् एते शब्दाः सन्ति। पयस् शब्दः अस्ति, पयस् शब्द अर्थद्वयं भवति। पयस् शब्दस्य अर्थद्वयम्। एकः अर्थः अस्ति जलम्, पय इत्युक्ते जलम्, और पयोधि अथवा पयोनिधि इत्युक्ते बादल। पयोधि अथवा पयो इत्युक्ते बादल। सुना होगा आपने शब्द पयोच, शब्द आया था, सकारांत हलंत पुल्लिंग शब्द पयोमुच। इतोपि पय शब्द से एक इतोपि अर्थः भवति
कः अर्थः जानाति वा कोऽपि? दुग्धम दुग्धम महोदय। दुग्धम, दुग्धम। पयः शब्द, पयः द्वारा बना हुआ पायसम, दूध से जो बनता है उसको खीर कहते हैं। तो पयः शब्द से अर्थ पायसम, अत्र पयः शब्द दुग्ध अर्थ है। तर्हि कुत्र दुग्धम कुत्र जलम इति वयं प्रसंगवशम् अथवा प्रकरणवश अर्थं कुर्मः। अस्तु, तर्हि अद्य वयं हलन्तशब्दानां पाठं पठामः। कः पठति पाठं? अक्षय महोदय। आं महोदय। पठति वा? आं पठामि। पठतु। पृष्ठसङ्ख्या 77। पाठस्य नाम कवयः क्रान्तदर्शिनः। पाठ्यबिन्दुः हलन्त नपुंसकलिङ्ग शब्दाः। इह संसारे अन्येभ्यः जन्मभ्यः नरजन्म दुर्लभम् अस्ति। तदपेक्षया विद्या अधिकं दुर्लभा वर्तते। किन्तु विद्यापेक्षया कवित्वम् अधिकं दुर्लभं भवतीति काचन प्रसिद्धा सूक्तिः अस्ति। वस्तुतः विद्याध्ययनं कविकर्म चेति द्वे अपि तपस्वी भवतः। ये तादृंसि तपांसि आचरन्ति ते लोके अवश्यमेव यशस्विनः भवन्ति। अस्माकं भारतवर्षे बहवः संस्कृतकवयः अभवन्। तेषु वाल्मीकिः आदिकविः आसीत्। व्यासादयः अपि महान्तः कवयः अभवन्। वाल्मीकिव्यासप्रभृतयः ऋषिकवयः आसन्। तेषां वचांसि पवित्राणि भवन्ति। अतएव वेदाः उपनिषदः पुराणानि च पवित्रग्रन्थरूपेण स्वीकृतानि सन्ति। कालिदास भवभूति प्रभृतयः अद्भुताः महाकवयः अत्युत्तमानि काव्यानि विरचय्य प्रभूतानि यशांसि अलभन्त। सुन्दरं, बहु उत्तमम्। अग्रिमं पाठं परिच्छेदं कः पठति? अहं पठामि महोदय। आं, स्वागतम्। यद्यपि सहृदय पाठकस्य कवेः च मनसि समाने स्तः, तथापि कवेः मनः विशेषेण कल्पनाकुशलं संवेदनशीलं च भवति। समाजे जयमानाः घटनाः सर्वे पश्यन्ति, परन्तु सर्वे ताभिः घटनाभिः प्रभाविताः न भवन्ति। सहृदयाः कवयः स्वकीयपरिवेशेन भृशं प्रभाविताः भवन्ति। तेषां द्रवीभूतानि चेतांसि काव्यरूपेण प्रवहन्ति। यदा कश्चन व्याधः क्रौञ्चमिथुनात् एकम् अवधीत् तदा व्यथितस्य वाल्मीकेः शोकः श्लोकरूपं प्राप्तवान्। फलतः अद्य उत्कृष्टं महाकाव्यं रामायणम् अस्माकं समक्षं वर्तते। न केवलं शोकः किन्तु प्रेम अपि काव्यस्य उपजीव्यं भवति। बहुषु महाकाव्येषु नायकनायिकानां प्रेमाणि वर्णितानि सन्ति। मानवीयप्रेम्णा सह प्रकृतिप्रेम अपि महाकवेः कालिदासस्य काव्यानां विषयः आसीत्। एते महाकवयः स्वकविकर्मणा यत्र
न गच्छति रविः तत्र गच्छति कविः इत्येतादृशं वचः चरितार्थयन्ति। वस्तुतः कविजगत् सामान्यजनानां जगतः भिन्नमेव भवति। कवयः स्वजगतः ब्रह्माणः भवन्ति। ते प्रजापतेः सम्पूर्णानि जगन्ति स्वस्वशैल्या स्वजगति समावेशयन्ति। ते न केवलं भूतं वर्तमानं किन्तु भविष्यत् अपि सम्यक् पश्यन्ति। अत एव सुष्ठु खलु उच्यते कवयः क्रान्तदर्शिनः इति। सुन्दरं, बहु उत्तमम्। एषः पाठः, एतस्मिन् पाठे कवीनां महत्त्वं, कवीनां विशेषता वर्णिता अस्ति। कवीनां विषये वर्णनम् अस्ति। कवि शब्दः कस्मिन् लिङ्गे? कवि शब्दस्य इकारान्तपुल्लिङ्गे इकारान्त पुल्लिङ्गे। विभक्तिः कथं भवति? कवि शब्दस्य प्रथमा विभक्तिः कविः कवि कवयः। कवि कवयः। समीचीनम्। कवयः क्रान्तदर्शिनः भवन्ति। क्रान्तदर्शिनः शब्दं दृष्ट्वा ज्ञानं भवति किमन्तः इति। इकारान्तपुल्लिङ्ग शब्दः। दर्शिन्, क्रान्तदर्शिन् नकारान्तः एषः शब्दः। क्रान्तदर्शिन्, क्रान्तदर्शी, क्रान्तदर्शिनौ, क्रान्तदर्शिनः। समीचीनम्। कवयः क्रान्तदर्शिनः भवन्ति। अत्र क्रियापदं यदि स्थापयामः तर्हि सामान्यं क्रियापदम् अस्ति अथवा भवति। कवयः क्रान्तदर्शिनः भवन्ति। कवयः कथं भवन्ति? कीदृशाः भवन्ति? क्रान्तदर्शिनः भवन्ति। अतः दर्शिन इति शब्दः अस्ति। दर्शन, दृश्य, पश्य। पश्यति इति दर्शी। यह पश्यति, जो देखता है, सह दर्शी, देखने वाले को दर्शी बोलते हैं। पश्यति, किंतु किम पश्यति? क्रांतं पश्यति। किम पश्यति? क्रांतं पश्यति, सः क्रान्तदर्शी। क्रांतं पश्यति इत्युक्ते किम्? क्रांतं वयं किं पश्यामः? यत् प्रत्यक्षम् अस्ति तत् पश्यामः। वर्तमाने यद् अस्ति तत् पश्यामः। सम्मुखे यद् अस्ति तत् पश्यामः। जितना हमारे सामने उपलब्ध है हम उतने को देख पाते हैं। अस्माकं नेत्रद्वयं पुरतः स्तः, नेत्रद्वयं पुरतः अस्ति, द्वे नेत्रे पुरतः स्तः, तर्हि वयं पुरतः एव पश्यामः। हम आगे जो चल रहा है वही देख पाते हैं। पीछे देखना हो तो कान से कुछ आवाज आई तो देख सकते हैं, अथवा कुछ हलचल अनुमान हुआ तो देख सकते हैं, लेकिन उसकी एक सीमा रहती, मर्यादा रहती। किंतु कवयः क्रान्तदर्शिनः भवन्ति। ते पुरतः अपि पश्यन्ति, पृष्ठतः अपि पश्यन्ति, वामतः दक्षिणतः सर्वत्र पश्यन्ति। कवयः वामतः दक्षिणतः सर्वत्र पश्यन्ति। क्रान्तम् इत्युक्ते सीमा, मर्यादाम् अतिक्रम्य, मर्यादायाः पारं, यत्र सीमा अस्ति, लिमिट अस्ति, लिमिट बहिर्गत्वा ते पश्यन्ति। तो जो हमारे सामने घटनाएं घट रही है हम उसको देखते हैं, लेकिन कवि क्या करते हैं? कुछ चीजों के अनुमान से, कुछ चीजों की स्थितियां देख करके भविष्य में क्या होने वाला है उसको भी वो देख लेते हैं। उनके नॉलेज, उनकी प्रतिभा इतनी होती है कि ते भूतकालम अपि सम्यक रूपेण पश्यन्ति।
वयं वर्तमानकाले अपि सर्वाः घटनाः न पश्यामः। सर्वाः घटनाः वयं न पश्यामः, किंतु केचन पश्यन्ति। आपने देखा होगा आचार्य चाणक्य के जीवन की घटना है। सर्वे मार्गेण गच्छन्ति, वयमपि मार्गे गच्छामः। तर्हि तत्र कण्टकः भवति, पाषाणखण्डः शिलाखण्डः भवति, अन्य विविधानि व्यवधानानि भवन्ति, बाधाः भवन्ति। वयं पश्यामः, शिरः उपरि कृत्वा अग्रे गच्छामः, तत्र प्रतिक्रियां न कुर्मः। किन्तु आचार्य चाणक्यः किं करोति? बाल्यकालस्य एषा घटना। सः किं करोति? गृहं गच्छति धावित्वा, ततः तक्रम् आनयति। आचार्य चाणक्यः एकवारं मार्गे गच्छति। यदा सः मार्गे गच्छति तर्हि मार्गे अनवधानकारणात् एकः कण्टकः आचार्य चाणक्यस्य पादे लग्नः भवति। एकः शूलः, एकः कण्टकः, एक कांटा उनके पैर में लग जाता है। यदा लग्नं भवति, वयं किं कुर्मः? कण्टकं निष्कासयामः, कण्टकं दूरे क्षिपामः, गच्छामः, अस्माकं कर्तव्यं समाप्तं। किन्तु आचार्य चाणक्यस्य चिन्तनं किम् आसीत्? सः गृहं गच्छति, तक्रम् आनयति। किम् आनयति? तक्रम् आनयति। तस्मिन् कण्टकपादपे, कण्टकस्य यः लघुपादपः अस्ति, लघुवृक्षः अस्ति, तत्र तक्रं स्थापयति, अनन्तरम् अग्रे गच्छति। जनाः पृच्छन्ति, भवान् एवं किमर्थं करोति? तदा तस्य नाम चाणक्यः नास्ति, तस्य नाम अस्ति विष्णुगुप्तः। ओ विष्णुगुप्त, भवान् किमर्थं तक्रं स्थापयति? तक्रं पिबति किमर्थं न? विष्णुगुप्तः वदति, एषः कण्टकपादपः अद्य मम पादे पीडां करोति, श्वः अन्यस्य पादे अपि पीडां करोति। तर्हि अत्र तक्रं किमर्थं स्थापयति भवान्? कण्टकम् उत्पाटयतु। कण्टकवृक्षः अस्ति, तस्य उत्पाटनार्थम्, उखाड़ने के लिए अहम किमर्थम बलम स्थापयामि? कांटे का पौधा है, कांटा मुझे एक बार लगा है, तो उस कांटे में मैं हाथ क्यों डालूं? उस कांटे को निकालने के लिए मुझे हाथ डालने की क्या जरूरत है? का आवश्यकता अस्ति? अहम तक्रम स्थापयामि, किंचित कालेन अत्र पिपीलिकाः आगच्छन्ति। कः आगच्छन्ति? पिपीलिकाः। हाँ, पिपीलिकाः तक्रपानार्थम आगच्छन्ति। ताः सर्वं वृक्षं फनन्ति, वो सारे पेड़ को अपने आप खोद देंगे और पेड़ जो है जड़ से नष्ट हो जाएगा। तो जो कवि होते हैं वो केवल कविता करने का उनका कार्य नहीं होता है। वो कैसे होते हैं? क्रांतदर्शी। वो भविष्य की घटनाओं को देखते हैं। हम समस्या का समाधान कितना करते हैं? बुखार आया तो क्रोसिन लेंगे, जड़ से उस बुखार को नहीं निकालते। लेकिन जो क्रांतदर्शी होते हैं उन चीजों को जड़ मूल से समाधान करते हैं। और उसी कारण आगे चलकर विष्णुगुप्त आचार्य चाणक्य के नाम से आज विश्व भर में प्रसिद्ध है। आचार्य चाणक्य काव्य रूपेण चाणक्य नीति ग्रंथम अलिखत लिखितवान। कौटिल्य अर्थशास्त्रम, कौटिल्य अथवा कौटल्य इति नामद्वयम्। कौटिल्यम अर्थशास्त्रम अथवा कौटिल्यम अर्थशास्त्रम लिखितवान। उनका लिखा हुआ चाणक्य नीति ग्रंथ और कौटिल्य अर्थशास्त्र आज पूरे विश्व के लिए एक आदर्श ग्रंथ अस्ति। और उन्होंने कैसे एक साधारण छात्र को पूरे भारत का ही नहीं, आर्यावर्त का सम्राट बनाया, आपने देखा होगा। तो ये बुद्धि होती है क्रांतदर्शी। ऐसे कवि जो होते हैं वो कैसे होते हैं? क्रांतदर्शी। और क्रांतदर्शी का एकम लक्षणम अत्र अस्ति। क्रांतदर्शिनः एकम लक्षणम। किम लक्षणम अस्ति? यत्र न गच्छति रविः तत्र गच्छति कविः। जहां न पहुंचे रवि वहां भी पहुंच जाए कवि। सूर्य की किरण जहां तक नहीं पहुंच सकती, तत्र पर्यंतम अपि कवेः चिंतनम कवेः मनः गच्छति। अस्तु, एतत् संसारम अस्ति। अस्मिन् संसारे, इह संसारे
बहुविधानि जन्मानि सन्ति। अत्र संसारे कतिविधानि जन्मानि सन्ति? किं किं जन्म अस्ति? मनुष्य जन्म, इतोपि कानि कानि जन्मानि सन्ति? धेनुः, धेनुः, महिषी, अश्वः, गजः, शुकः, मयूरः, काकः, शुनकः, गृहगोधिका, पिपीलिका, शूकरः, बहुविधानि जन्मानि सन्ति। अत्र सर्वोत्तमं जन्म मनुष्य जन्म किमर्थं? कः वक्तुं शक्नोति? पश्यतु, मयूरस्य जन्म कियत् सुन्दरमस्ति। विचार शक्ति एवं सर्वोत्तमं जन्म मयूरस्य नास्ति वा? कोकिलस्य अपि नास्ति? मनुष्यः एव मनुष्यः बुद्धिमानः अस्ति। एते बुद्धिमानः शरीराणि द्विप्रकारकाणि भवन्ति। द्विप्रकार। एकः प्रकारः यत् कर्म कृतम् अस्ति तस्य फलं प्राप्नोति, भोगयोनि इति वदामः। शरीरं द्विविधम्, एकं भोगयोनि, द्वितीयं कर्मयोनि। कर्मशरीरं यत्र भवति तत्र पूर्वकृतं कर्म, तस्य कर्मणः फलं तु अवश्यं प्राप्नुमः, किन्तु नूतनं कर्म कर्तुम् अधिकारः भवति। नूतनं कर्म कर्तुम् अधिकारः भवति, किन्तु यत्र भोगयोनिः भवति तत्र कर्म कर्तुम् अधिकारः नास्ति। गाय, भैंस, बैल, पशु, पक्षी जितनी भी योनियां हैं, उनको पिछले जन्मों में जो जो कर्म किए हैं उनको वो इस जन्म में भोग रहे हैं, लेकिन उनके पास नया ऑप्शन नहीं है, बुद्धि, नया कर्म करने का अधिकार नहीं है। लेकिन मनुष्य चाहे तो एक अच्छे से अच्छा कर्म करके बहुत ऊंची उन्नति कर सकता है, ऊंचे लेवल तक जा सकता है, और वो चाहे तो जहां पर है वहां से डाउन में भी जितना जाना चाहे जा सकता है। अधिकार द्वयमपि तस्य समीपे अस्ति। अतः मनुष्य जन्म सर्वश्रेष्ठम। अच्छा, आपने कहा बुद्धि, मनुष्य के पास बुद्धि होती, दूसरे प्राणियों के पास बुद्धि नहीं होती क्या? होती है, बुद्धि है, होती है। लेकिन इंस्टिंक्ट है। अन्य प्राणिनां समीपे बुद्धि भवति वा? कथं भवति? पिपीलिकायां बुद्धिः कथं भवति? पिपीलिकायां यत्र मधुरं भवति अम्बा यत्र यत्र मधुरं स्थापयति पिपीलिकाः अस्माकं मित्राणि, तत्र गत्वा तिष्ठन्ति, सङ्केतं कुर्वन्ति। समीचीनम्, अत्र मधुरम् अस्ति, आगच्छतु, मिलित्वा खादामः। उत्तमम्। अन्य पशु पक्षिणाम् अपि बुद्धिः भवति इति कथं जानीमः? यदा पिपीलिका गच्छति, मार्गे हस्तं स्थापयतु। यदि बुद्धिः नास्ति तर्हि पिपीलिका किं करोति? तत्रैव साक्षात् गच्छति, किन्तु सा तत्र गच्छति अथवा मार्गं परिवर्तयति? मार्गं परिवर्तयति। इत्युक्ते बुद्धिः अस्ति, सा जानाति मार्गः अवरुद्धः अस्ति, अत्र गन्तुं न शक्यते, अतः सा अन्यत्र गच्छति। शुनकः, अन्य प्राणिनामपि तथैव भवति। अतः बुद्धिः अस्ति एव, तेषु बुद्धिः नास्ति इति नास्ति, किन्तु तेषां बुद्धिः सीमिता अस्ति, लिमिटेड। यावत् रिचार्ज कृतम् अस्ति तावत् एव ते कार्यं कर्तुं शक्नुवन्ति, पुनः रिचार्ज ऑप्शन बहु अधिकः न भवति। शुकः अस्ति, रटनस्य सामर्थ्यम् अस्ति, अतः सः रटितुं शक्नोति, किन्तु अन्य प्राणिनः रटितुं न शक्नुवन्ति, अतः तेषां बुद्धिः तावती सीमिता अस्ति। तस्य बहु अधिकः विस्तारः कुत्रचित् एव अपवादरूपेण भवति, किन्तु मनुष्यस्य कृते सः ऐन्स्टीन् भवितुं शक्नोति, सः वराहमिहिरः, आर्यभट्टः भवितुं शक्नोति, सः बहुविधानां ऋषीणां तुल्यः भवितुं शक्नोति। अत्र वाल्मीकिः, विश्वामित्रः, व्यासः, पतंजलिः, कपिलः, कणादः, अग्निः, वायुः, आदित्यः, अंगिरा, एते महान्तः ऋषयः अभवन् तपः कृत्वा।
भगवान श्रीकृष्णः भगवान श्रीरामः परशुरामः मनुष्य शरीरे एव एते सर्वे महान्तः उन्नतं तपः कृत्वा उन्नतं स्थानं प्राप्तवन्तः। सर्वं सामर्थ्यं नरजन्मनि अस्ति। अतः सर्वजन्मसु नरजन्म विशिष्टम् अस्ति। अस्तु, पाठं प्रति वयम् अग्रे सरामः। इह इति अव्ययम् अस्ति। इह इति किम् अस्ति? अव्ययम्। इह शब्दस्य अर्थ अत्र इति भवति। अत्र अथवा एतस्मिन् संसारे एवमपि अर्थः भवति। अस्मिन् अथवा अत्र। इह संसारे इत्युक्ते एतस्मिन् संसारे। संसारे शब्दस्य पर्यायवाची शब्दः अस्ति वा कोऽपि? जगत् जगत् हाँ, जगत् शब्दस्य सप्तमी भवति जगति। इह जगति अन्येभ्यः जन्मभ्यः नरजन्म दुर्लभम् अस्ति। नरजन्मः विसर्गः नास्ति। मुद्रणदोषः खलु? नरजन्मः दुर्लभम् अस्ति। विसर्गः आवश्यकः खलु? न किमर्थम्? आवश्यकम् आवश्यकं खलु? आवश्यकम् हाँ, किमर्थम् आवश्यकम्? जन्मन् प्रातिपदिकम् अस्ति, जन्म एव अस्ति न महोदय? जन्म इति प्रातिपदिकं कर्ता। नकारान्तम्। अतः स्थूलाक्षरेण लिखितमस्ति। नरजन्म दुर्लभः अस्ति एवं लिखितमस्ति वा? न, न दुर्लभम् कर्ता। अस्ति नपुंसकलिङ्गे। नरजन्म दुर्लभम् अस्ति। जन्म करता है वो। कर्ता है, किंतु नरजन्मः अत्र विसर्गः न भवति। नरजन्म किमर्थं? नकारान्त नपुंसकलिङ्ग प्रातिपदिकमस्ति। पाठ्यबिन्दुं स्मरति खलु? हाँ, नाम नामनि नामानि, जन्म जन्मनि जन्मानि। अन्येभ्यः जन्मभ्यः का विभक्तिः? अन्येभ्यः बहुवचनं। बहुवचनं सत्यं। का विभक्तिः? षष्ठी विभक्तिः बहुवचनं। षष्ठी विभक्तिः। पंचमी अन्येभ्यः पंचमी बहुवचन। पंचमी बहुवचन। पंचमी बहुवचन। अन्येभ्यः जन्मभ्यः तुलना भवति, तत्र पंचमी विभक्ति भवति। दूसरों से अच्छा तुलना अस्ति, अतः पंचमी विभक्ति। अन्येभ्यः जन्मभ्यः उभयत्र स्थानद्वये अपि पंचमी बहुवचनम्। अस्ति किमस्ति? अस्ति किमस्ति? दुर्लभम् अस्ति। एकः शब्दः आवश्यकः, शब्दद्वयं मास्तु। अस्ति किमस्ति? दुर्लभम् अस्ति। नरजन्म अस्ति। दुर्लभम् अस्ति। किमस्ति? दुर्लभम् अस्ति। किं दुर्लभम् अस्ति? नरजन्म दुर्लभम् अस्ति। संसारे नरजन्म दुर्लभम् अस्ति। कुत्र नरजन्म दुर्लभम् अस्ति? संसारे अस्ति। कस्मिन् संसारे अथवा कुत्र संसारे नरजन्म दुर्लभम् अस्ति? ये नरजन्म दुर्लभ अस्ति। इह संसारे नरजन्म दुर्लभम् अस्ति। इह संसारे एकः शब्दः आवश्यकः। इह संसारे केभ्यः नरजन्म दुर्लभम् अस्ति? इह संसारे अन्येभ्यः नरजन्म दुर्लभम् दुर्लभ अस्ति। अन्येभ्यः अथवा जन्मभ्यः
प्रथमं किं स्वीकुर्मः? अन्येभ्यः। अन्येभ्यः लेंगे तो वाक्यं पूर्णं भवति वा, सार्थकं भवति वा? न न। जन्मभ्यः न। ये नरजन्म जन्मभ्यः जन्मभ्यः। इह संसारे जन्मभ्यः नरजन्म दुर्लभम् अस्ति। इह संसारे केभ्यः जन्मभ्यः नरजन्म दुर्लभम् अस्ति? इस संसारे इह अन्येभ्यः संसारे जन्मभ्यः नरजन्म दुर्लभम् अस्ति। अस्मिन् संसारे, एतस्मिन् संसारे अन्यानि जन्मानि सन्ति। अन्येभ्यः जन्मभ्यः मनुष्य जन्म दुर्लभम अस्ति। सुलभम सरलतया लभ्यते लाभः भवति, प्राप्तिः भवति। तत् सुलभम। दूर अर्थात कष्टेन लभते, कष्टेन लब्धं भवति, लाभः भवति, प्राप्तिः भवति। तत् दुर्लभम। सु इत्युक्ते सरलम, दूर इत्युक्ते कष्टम। दुर्लभम कष्टेन प्राप्तं भवति। नरजन्म सरलतया मिलति वा? महता कष्टेन प्राप्तं भवति। अन्येभ्यः जन्मभ्यः नरजन्म दुर्लभम् अस्ति। नरजन्म तदपेक्षया विद्या अधिकं दुर्लभा वर्तते। तदपेक्षया का अधिकं दुर्लभा वर्तते? तदपेक्षया विद्या अधिकं दुर्लभा वर्तते। विद्या अधिकं। मनुष्य जन्म अपेक्षया विद्या अधिकं दुर्लभा अस्ति वा? एतत् वचनं सत्यमस्ति वा? आम् आम्। कथं कथं वक्तुं शक्नुमः? कैसे कह सकते इस तथ्य को? पुस्तक में लिखा इसलिए नहीं। कथम एतत् सत्यम? प्रमाणम किम? बिना कैसे कहेंगे? विद्यया नरजीवं पशु समानम्। मनुष्याः संसारे बहवः सन्ति। संसारे मनुष्याः बहवः सन्ति, किन्तु सर्वेषां समीपे विद्या अस्ति वा? विद्या सर्वेषां मनुष्याणां समीपे अस्ति वा? न। नास्ति। हाँ, यदि यः मनुष्यः अस्ति सर्वे विद्यायुक्ताः विद्वान् अस्ति तर्हि विद्या सुलभा। किन्तु विद्या निमित्तं कियत् कष्टं करणीयम्। मनुष्य जन्म मिलति, तत्पश्चादपि मनुष्य जन्मना सह, जैसे हम एक मोबाइल खरीदते हैं, मोबाइल लेते ही आजकल सिम कार्ड साथ में मिल जाता है, अथवा सिम कार्ड खरीदते ही उसके साथ डेटा फ्री मिलता है। मनुष्य जन्म के साथ, प्रत्येक जन्म के साथ विद्या फ्री मिलती है क्या? तर्हि तो बाल मंदिर, शिशुवाटिका, विद्यालयः, महाविद्यालयः एतेषाम् आवश्यकता भवति वा? नास्ति। नरजन्म अस्ति, किन्तु अधुनापि बहवः जनाः विद्या प्राप्तिं न कुर्वन्ति। तेषां समीपे अद्य अपि विद्या नास्ति। सत्यम् एतत्? आम् अथवा न? आम् सत्यम्। तर्हि मनुष्य जन्म अपेक्षया विद्या कठिना अस्ति, दुर्लभा अस्ति। तस्य कृते मनुष्य जन्म प्राप्ति अनन्तरमपि महत् कष्टं करणीयं भवति, महत् तपः करणीयं भवति, महान् परिश्रमः करणीयः भवति। महत् कष्टं, महत् तपः, महान् परिश्रमः, परिश्रमः पुल्लिङ्गे, महान् परिश्रमः, महान् प्रयत्नः, कष्टम तपः नपुंसकलिंगे, महत् कष्टम, महत् तपः। सम्यक्? हाँ, तदपेक्षया विद्या अधिकं दुर्लभा। किन्तु यः मनुष्यः विद्यावान् अस्ति, विद्वान् अस्ति, विद्यायुक्तः अस्ति, सः सर्वः अपि कविः अस्ति। एतत् तथ्यं वा? न। न। तर्हि विद्या अपेक्षया अपि अधिकं कष्टकरं किमस्ति? कवित्वं। नरजन्म वस्तुतः दुर्लभमस्ति,
नरजन्म अपेक्षया विद्या इतोपि दुर्लभा। विद्या अपेक्षया कवित्वम् अधिकं दुर्लभं भवति इति एका सूक्तिः अस्ति। काचन सूक्तिः, काचन एका सूक्तिः प्रसिद्धा अस्ति। नरत्वं दुर्लभं लोके इति एका सूक्तिः अस्ति। तत्र कवित्व विषये अपि उक्तमस्ति। विद्या अपेक्षया अपि अधिकं कष्टकरं किमस्ति? कवित्वं। वस्तुतः विद्याध्ययनं कविकर्म चेति द्वे अपि तपसी भवतः। वस्तुतः विद्याध्ययनम् एकं तपः अस्ति। वस्तुतः कविकर्म अपि एकं तपः अस्ति। वस्तुतः विद्याध्ययनं कविकर्म चेति द्वे अपि तपसी भवतः। तपसी का विभक्तिः किं वचनम्? तपः, तपसी, तपांसि। किं वचनं? द्विवचन। किमर्थं द्विवचनम् अत्र? विद्या अध्ययनं विद्या तथा कविकर्म। अध्ययनम् एवं कवि कर्म। द्वे तपसी भवतः। अग्रे अस्ति तादृशी इति शब्दः नूतनः अस्ति। अस्माकं हलन्त शब्देषु नपुंसकलिङ्ग शब्देषु न आगतमस्ति। अहम् अत्र चैट् बॉक्स मध्ये लिखित्वा स्थापयामि। तादृशी एतस्य अन्तिमं व्यञ्जनं किम् अस्ति? अन्तिमं स्वरं न पृच्छामि, अचं न पृच्छामि। अन्तिमं व्यञ्जनं किम् अस्ति अत्र? तादृशी श। तर्हि मध्ये यत् अनुस्वारः अस्ति तत् निष्कासयामः। अनुस्वारः बहुवचने आगच्छति। तर्हि अनुस्वारं निष्कासयामः। तर्हि प्रातिपदिकं किं भवति? तादृश। तादृश किं भवति? तादृश। तादृश। तो तादृश या श अस्ति, स हलन्त अस्ति। पश्यन्तु, तादृश इति प्रातिपदिकं। किं प्रातिपदिकं? तादृश। तादृश। एतस्य रूपाणि कथं भवन्ति? अहं वदामि। वदतु। तादृक्, तादृशौ, तादृशः पुल्लिङ्गे। तादृशी, तादृश्यौ, तादृश्यः स्त्रीलिङ्गे। सुन्दर। तादृश, तादृशी, तादृंशी नपुंसकलिङ्गे। तादृशी, तादृंशी, तादृंशी। दूरवाणी किञ्चित् परिवर्तितमस्ति। तादृशी लिखितमस्ति, अतः अहं न लिखामि, अत्र समयं न यापयामि। अत्र अनुस्वारः आगच्छति उपरि। तादृशी, तादृक्, तादृशी, तादृशी। एषः तालव्य शकारान्त शब्दः। वयं मूर्धन्य शकारान्त शब्दं पठितवन्तः, वयं दन्त्य शकारान्तं शब्दं पठितवन्तः। तादृश शब्दः अस्ति तालव्य शकारान्तः शब्दः। सम्यक्। एकवचनं द्विवचनम् अहम् अत्र लिखितवान्। बहुवचनं भवन्तः पुस्तके पश्यन्तु। तादृशी, तपः शब्द नपुंसकलिङ्ग, अतः तादृक् तपः। तादृशी तपसी, तपसी। तादृशी तपांसि। किन्तु तालव्य शकारान्त एषः एकः शब्दः। तादृश द्वित्राः शब्दाः सन्ति। कीदृक्,
तादृक् यादृक् इति एवं कैसा इति अर्थे। ये तादृंसि इत्युक्ते विद्याध्ययनं कविकर्म चेति तप एतादृंसि तपांसि आचरन्ति ते जनाः, ते इत्युक्ते ते मनुष्याः, ते जनाः लोके अवश्यमेव यशस्विनः भवन्ति, अवश्यमेव सफलाः भवन्ति। एतत् वाक्यं स्पष्टं सर्वेषां? आम्। कस्यापि अस्पष्टम् इति तु न? अस्माकं भारतवर्षे बहवः संस्कृतकवयः अभवन्। क्रियापदं किमस्ति अत्र? अभवन् अभवन्। के अभवन्? कवयः अभवन्। कवयः अभवन्। संस्कृतकवयः अभवन्। अत्र संस्कृत इति भिन्नः शब्दः नास्ति, एकः एव शब्दः अस्ति। अत्र ज्ञानं कथं भवति? कुत्रचित् एकः शब्दः वदामि, कुत्रचित् शब्दद्वयम् अस्ति इति वदामि। कोऽपि नियमः अस्ति वा? एवं कथं ज्ञानं भवति? संस्कृतकवयः एकः शब्दः अथवा द्वौ शब्दौ, कथं ज्ञानं भवति? एकः शब्दः। एकः शब्दः। एकः शब्दः, कथं ज्ञानं भवति? बीच में लाइन है ना? मध्ये मध्ये संयोजक चिह्नम् अस्ति। इतोपि यः भिन्नः शब्दः भवति तस्य कृते पृथक् विभक्तिः भवति। संस्कृतशब्दे कापि विभक्तिः अस्ति वा? नास्ति। नास्ति। तस्य विभक्तिः अन्ते अस्ति, अन्तर्निहिता अस्ति, इनबिल्ट। अतः संस्कृत इति भिन्नः शब्दः नास्ति, संस्कृत इति अव्ययमपि नास्ति। अतः संस्कृतकवयः एकः शब्दः। अभवन्, के अभवन्? संस्कृतकवयः अभवन्। कति संस्कृतकवयः अभवन्? बहवः संस्कृतकवयः अभवन्। बहवः संस्कृतकवयः अभवन्। सुन्दरम्। कुत्र बहवः संस्कृतकवयः अभवन्? भारतवर्षे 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 अभवन्। कवयः तेषां भारतवर्षे बहवः कवयः संस्कृतकवयः अभवन्। अस्माकं भारतवर्षे भारतवर्षे कवयः अभवन्। संस्कृतकवयः अभवन्। यदि प्रश्नं पूर्वम् अहं करोमि कुत्र, किन्तु कुत्र इति न पृच्छामि, बहवः संस्कृतकवयः अभवन्। अधुना अस्माकं केषां बहवः संस्कृतकवयः अभवन् एवं प्रश्नं करोमि तर्हि वाक्यं सुसङ्गतं भवति वा? अस्माकं बहवः संस्कृतकवयः अभवन् एवं करोमि तर्हि वाक्यं सुसङ्गतं भवति वा? भारतवर्षे न बोल करके सीधा पहले अस्माकं शब्दं स्वीकरो, भवति वा? न। अतः भारतवर्षे इति प्रथमं प्रश्नः, अनन्तरं केषां भारतवर्षे? अस्माकं भारतवर्षे। अक्षय महोदय पृष्टवान् अस्ति भवतीति कवित्वम् अधिकं दुर्लभं भवतीति काचन प्रसिद्धा सूक्तिः अस्ति। भवतीति इत्युक्ते किम्? अत्र शब्दद्वयम् अस्ति, भवति इति। विद्या अपेक्षया कवित्वम् अधिकं दुर्लभं भवति इति सूक्तिः, इति काचन प्रसिद्धा सूक्तिः अस्ति। अस्तु, अस्माकं भारतवर्षे बहवः संस्कृतकवयः अभवन्। तेषु, उनमें, यदि उनको मिला करके यदि तुलना करनी तो उनमें, तर्हि षष्ठी अथवा सप्तमी विभक्ति। किंतु उनकी अपेक्षा से, उनको छोड़ करके यदि तुलना अस्ति तर्हि तेभ्यः, अन्येभ्यः, जन्मभ्यः। तेषु वाल्मीकिः आदिकविः आसीत्। बहवः संस्कृतकवयः सन्ति, तेषु कविषु एकः संस्कृतकविः अस्ति, वाल्मीकिः। कः अस्ति कविः? वाल्मीकिः। वाल्मीकिः आदिकविः अस्ति। वाल्मीकिः आदिकविः अस्ति। वस्तुतः
प्राचीनकाले वेदाः एतादृशानि शास्त्राणि काव्यरूपेण लिखितानि सन्ति, किन्तु तानि वैदिककाव्यानि। किन्तु लौकिककाव्यरूपेण सर्वप्रथमं काव्यम् इत्युक्ते वाल्मीकीय रामायणम्। अतः वाल्मीकीय रामायणस्य रचनां कृतवान् महर्षिः वाल्मीकिः। वाल्मीकिः आदिकविः अस्ति। व्यासादयः अपि महान्तः कवयः अभवन्। व्यासादयः, व्यास आदयः, व्यासः इतोपि भिन्न भिन्नः ऋषयः। व्यास आदिः, व्यासादिः इकारान्त पुल्लिङ्गः शब्दः। यथा अनुजादयः गतवर्षे भवन्तः पठितवन्तः वस्त्राणि क्रीणामि इति पाठे। अनुजादयः जानन्ति, अहं न जानामि, अहं न स्मरामि। संगणकीय वस्तूनाम् आपणः कुत्र अस्ति, अहं न जानामि, अनुजादयः जानन्ति। पूर्वपाठे अपि आगतं प्रभृतयः। आम् सीता सावित्री प्रभृतयः। तर्हि प्रभृति शब्दस्य तथैव आदि, व्यास आदि, व्यासादिः, व्यासादिः, व्यासादि, व्यासादयः, व्यास आदयः अपि महान्तः कवयः अभवन्। वाल्मीकिः आदिकविः अस्ति, तदनन्तरं व्यासः इत्यादयः अन्येपि महान्तः कवयः, सामान्यः कवयः न, महान्तः कवयः अभवन्। वाल्मीकि व्यास प्रभृतयः, पुनः प्रभृति शब्दः आगच्छति। प्रभृति इत्युक्ते इत्यादि। वाल्मीकि व्यास आदयः ऋषिकवयः आसन्। ते कवयः अपि आसन्, ऋषयः अपि आसन्, अतः ऋषिकवयः आसन्। तेषां वचांसि पवित्राणि भवन्ति। वचांसि किं प्रातिपदिकम्? वचस्। एकवचनं, द्विवचनं, बहुवचनं कथं? वचः, वचः वचः, वचसि, वचांसि, वचांसि। सुन्दरं। वचः, वचसि, वचांसि। तेषां वचः पवित्रं भवति। तेषां वचसि पवित्रे भवतः। तेषां वचांसि पवित्राणि भवन्ति। अतएव तेषां वचनानि पवित्राणि भवन्ति। अतः वेदाः, उपनिषदः, पुराणानि च पवित्रग्रन्थरूपेण स्वीकृतानि सन्ति। वेदाः पवित्रग्रन्थाः, उपनिषदः पवित्रग्रन्थाः, पुराणानि पवित्रग्रन्थाः, एतानि सर्वाणि पवित्रग्रन्थरूपेण स्वीकृतानि सन्ति। वेदाः पुल्लिङ्ग, स्त्रीलिङ्ग अथवा नपुंसकलिङ्ग, कीदृशः शब्दः? पुल्लिङ्ग शब्दः। नपुंसकलिङ्ग। पुल्लिङ्ग शब्दः। वेदाः नपुंसकलिङ्ग। न, वेदाः पुल्लिङ्ग शब्दः। वेदः, वेदौ, वेदाः। पुल्लिङ्ग। वेदाः पुल्लिङ्ग शब्दः। समीचीनम्। उपनिषदः कीदृशः? चिन्तयित्वा वदन्तु, शीघ्रतायां न वदन्तु। उपनिषदः कीदृशः शब्दः? पुल्लिङ्गः। सकारान्त नपुंसकलिङ्ग। दकारान्त पुल्लिङ्ग। अनन्त पुल्लिङ्ग शब्दः। विस्मृतं वदनु। उपनिषदौ, उपनिषदः। नपुंसकलिङ्ग। पुल्लिङ्ग। नपुंसकलिङ्ग। नपुंसकलिङ्ग शब्दः। पुल्लिङ्ग, दकारान्त पुल्लिङ्ग शब्दः। उपनिषद, उपनिषद, उपनिषदौ, उपनिषद। कौन से पाठ में आया था? उपनिषद। पुल्लिङ्ग। प्रथम पाठ, प्रथम पाठ। उपनिषद, भारतस्य पेजे। उपनिषदौ। पंचमः पाठः। उपनिषद आपद, आपदौ, आपदः। विपद, विपदौ, विपदः। संसद, संसदौ, संसदः। परिषद,
परिषदौ परिषदः उपनिषद उपनिषदौ उपनिषदः दकारांत स्त्रीलिंगः किमन्तः शब्दः दकारान्त दकार स्त्रीलिङ्ग स्त्रीलिङ्गः उपनिषद शब्दः दकारान्तः स्त्रीलिंगः किमन्तः शब्दः दकारान्त स्त्रीलिंगः वेदाः पुल्लिंग शब्दः उपनिषद स्त्रीलिंग शब्दः पुराणानि नपुंसकलिंग शब्दः एवं संभवति कदाचित् पुल्लिंग स्त्रीलिंग नपुंसकलिंग अन्तिमं वाक्यमस्ति पुराणानि अतः तस्य अनुसारेण पवित्र ग्रन्थरूपेण स्वीकृतानि सन्ति कालिदास भवभूति प्रभृतयः कालिदासः एकः महान् कविः भवभूतिः संस्कृतस्य प्रसिद्धः कविः कालिदास भवभूति प्रभृतयः इत्यादयः बाणः इत्यादि बहवः कवयः हर्षः कालिदास भवभूति प्रभृतयः अद्भुताः महाकवयः अत्युत्तमानि काव्यानि विरचय्य प्रभूतानि यशांसि अलभन्त अलभन्त लभते लभेते लभन्ते एक बारं वदन्तु लभते लभेते लभन्ते भूतकाले भवति अलभत अलभेताम् अलभेताम् अलभन्त हाँ वस्तुतः अत्र यशांसि शब्दः द्वितीया विभक्ति अस्ति वयं सामान्य रूपेण यशांसि शब्दं स्वीकुर्मः किन्तु यशांसि शब्दः प्रथमा विभक्ति अस्ति यशः यशसि यशांसि प्रथमायामपि तथैव भवति द्वितीयायामपि यशः यशांसि यशः प्राप्तवान् यशः अलभत अत्र द्वितीया विभक्ति भवति प्रभूतं यशः अलभत प्रभूते यशसि अलभत प्रभूतानि यशांसि अलभत एकवचने अलभेताम् अलभन्त बहुवचने कालिदासः भवभूतिः बाणः श्रीहर्षः अनेके कवयः अभवन् तेषाः कवयः महान्तः कवयः महाकवयः उत्तमानि काव्यानि रचितवन्तः किन्तु कथम् उत्तमानि अति उत्तमानि बहु उत्तमानि काव्यानि विरचय्य विरचय्य किमन्तः शब्दः विरचत विरच्य इति न विरच्य नहीं हुआ विरचय्य कैसे बना रच धातु रचयति इति प्रयोगः भवति रचति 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 रचयति णिजन्त प्रयोगः अस्ति चोरयति चिन्तयति पूजयति तथैव रचति इति क्रियापदं नास्ति रचय्य रचयति अस्ति अतः रचय्य प्रभूतानि प्रभूतानि इत्युक्ते बहूनि अत्यधिकानि यद्यपि सहृदयपाठकस्य मनः कवेः च मनः यद्यपि सहृदयपाठकस्य कवेः च मनसि समाने स्तः यः सहृदयपाठकः भवति तस्य मनः कवेः मनः द्वे अपि मनसि समाने स्तः तथापि कवेः मनः विशेषेण कल्पनाकुशलं भवति संवेदनशीलम् अपि भवति सहृदयपाठकः भवति सः अपि संवेदनशीलतापूर्वकं पठति कविः अपि काव्यं करोति संवेदनशीलतापूर्वकं करोति द्वे अपि मनसि समाने भवतः कवेः मनः विशेषेण कल्पना कुशलं भवति विशेषेण संवेदनशीलं भवति समाजे जायमानाः घटनाः सर्वेपि पश्यन्ति
समाजे या कापि घटना घटिता भवति तां घटनां सर्वे पश्यन्ति समानरूपेण, किन्तु ताभिः घटनाभिः सर्वे समानरूपेण प्रभाविताः न भवन्ति। समाजे एका घटना भवति, घटना सामान्या अस्ति, समाना अस्ति, किन्तु सर्वे समानरूपेण प्रभाविताः न भवन्ति। एका घटना भवति, तया घटनया एकः मनुष्यः प्रसन्नः भवति, द्वितीयः दुःखितः भवति, तृतीयः न दुःखितः भवति न प्रसन्नः भवति, एवं संभवति। अतः समानरूपेण प्रभावः न भवति घटनायाः। सहृदयाः कवयः स्वकीय परिवेशेन वृषं प्रभाविताः भवन्ति, किन्तु सामान्या अपि घटना भवति तर्हि यः सहृदयः कविः भवति सः तया घटनया वृषम् इत्युक्ते अत्यधिकं प्रभावितः भवति। कदाचित् समाजे बहुविधाः सामान्यघटनाः भवन्ति, वयं चिन्तयामः एतत् किम् अस्ति, पर्यावरणस्य दोषः, भ्रष्टाचारः, लघु लघु घटना, कार्यं कुर्मः तर्हि एतत्तु आवश्यकम्, अनिवार्यम्, अस्माकं कृते सा सामान्या घटना भवति। किन्तु ये सहृदयाः कवयः भवन्ति ते लघु घटनां दृष्ट्वा अपि द्रवीभूताः भवन्ति, बहु अत्यधिकं प्रभाविताः भवन्ति। पुनः तेषां हृदयं यदा द्रवीभूतं भवति, पीडाम् अनुभवति, तर्हि ते किं कुर्वन्ति, तेषां द्रवीभूतानि हृदयानि चेतांसि, चेतांसि इत्युक्ते मनांसि, हृदयानि काव्यरूपेण प्रवहन्ति। यदा यदा ते पीडाम् अनुभवन्ति, कष्टम् अनुभवन्ति, तर्हि ते किं कुर्वन्ति, काव्यरचनां कुर्वन्ति, तेषां हृदयानि काव्यरूपेण प्रवहन्ति। यदा कश्चन व्याधः, काचन, कश्चन, किञ्चित् इत्यादयः शब्दाः आगच्छन्ति, एकः इति अर्थः। यदा एकः व्याधः, कश्चन व्याधः, किन्तु निश्चितः नास्ति कः व्याधः इति, नाम परिचयः नास्ति। यदा कश्चन व्याधः क्रौञ्चमिथुनात् एकम् अवधीत्, तदा व्यथितस्य वाल्मीकेः शोकः श्लोकरूपं प्राप्तवान्। एकः वृक्षः आसीत् वने, एकः वृक्षः अस्ति, तत्र क्रौञ्चपक्षिद्वयं, नर तथा मादा क्रौञ्चपक्षिद्वयं सुखेन परिवाररूपेण तत्र स्थितौ आस्ताम्, उपविष्टवन्तौ आस्ताम्। यदा तौ स्वपरिवारे, स्वगृहे, स्वनीडे सुखेन आस्तां, तदा एकः व्याधः तत्र आगच्छति। सः व्याधः शिकार मृगयार्थं तत्र आगच्छति। सः क्रौञ्चपक्षिणं पश्यति, बाणं मुञ्चति। क्रौञ्च मिथुनम युगलम अस्ति, दोनों पक्षी अपने घोंसले में बैठे थे। एकम क्रौञ्च पक्षिणम, नर पक्षिणम सह बाण द्वारा मारयति, प्रहारं करोति। बाणस्य प्रहारेण क्रौञ्च पक्षी मृतः भवति। ताम दृष्ट्वा द्वितीया क्रौञ्च पक्षी विरह वेदनाम अनुभवति, अपने पति की मृत्यु देखकर सा अपि प्राणान् त्यजति। एतां घटनां महर्षिः वाल्मीकिः दूरतः पश्यति। सः बहु दुःखितः भवति। विरह वेदना या भवति, तां वेदनां सः वाल्मीकिः कविः अनुभवति। एषः व्याधः मारयति, सः पीडितः न भवति, सः दुःखितः न भवति, सः प्रसन्नः भवति। क्रौञ्चस्य वधेन तस्य आनन्दः भवति। ओ, मम कृते भोजनं प्राप्तं। यदा द्वितीयः क्रौञ्च पक्षी, मादा क्रौञ्च पक्षी अपि प्राणान् त्यक्तवान्, सः इतोपि प्रसन्नः भवति। मम कृते अनायासेन विना प्रयत्नं द्वितीयः अपि पक्षी प्राप्तः। किन्तु एतामेव घटनां दृष्ट्वा कविः वाल्मीकिः बहु दुःखितः भवति। सः शोकाकुलः, शोकयुक्तः भवति। तस्य शोकः श्लोकरूपेण प्रवाहितः भवति। वाल्मीकि ऋषेः
शोकः एव श्लोकरूपेण आगच्छति। सः श्लोकः एव संस्कृतकाव्यस्य प्रथमः श्लोकः, लौकिकसंस्कृतकाव्यस्य आदिमः श्लोकः इति अस्ति। यदा एतं श्लोकं महर्षिः नारदः शृणोति सः महर्षि वाल्मीकिं निवेदयति, भवान् तु उत्तमः कविः अस्ति, उत्तमं काव्यं करोति, अतः भवान् भगवतः श्रीरामस्य जीवनचरितं किमर्थं न लिखति, भवान् लिखतु इति सः निवेदनं करोति। तर्हि समाजे घटना भवति, तया घटनया सहृदय कविः भवति, तस्य हृदयं शीघ्रं प्रभावितं भवति, संवेदनशीलं भवति। एक घटना से ही क्रौंच के मरने से ही व्याध के ऊपर प्रसन्नता का असर हुआ, प्रभाव हुआ, और वाल्मीकि के ऊपर दुख का। तो कवि जो होते हैं सहृदय होते हैं, उनको छोटी छोटी बातें भी बहुत पीड़ा देती है, कष्ट देती है। सामान्य लोगों के लिए वो चीजें उतनी दुखदायी नहीं होती। तो ये कवि का हृदय था। एतया घटनया एव अत्र काव्यस्य प्रारम्भः अभवत्। अग्रे श्लोकः अपि आगच्छति, वयं तत्रैव पठामः। तदा वाल्मीकिः व्यथितस्य वाल्मीकेः, व्यथित इत्युक्ते दुःखितः, दुःखितस्य वाल्मीकेः शोकः श्लोकरूपं प्राप्तवान्। वाल्मीकेः यः शोकः आसीत्, यत् दुःखम् आसीत्, तत् दुःखमेव श्लोकरूपेण आगतम्। फलतः अद्य उत्कृष्टं महाकाव्यं रामायणम् अस्माकं समक्षं वर्तते। सः शोकः श्लोकरूपेण आगतः, तस्य फलतः परिणामतः परिणामस्वरूपम् अद्य उत्कृष्टं महाकाव्यम् अस्माकं सम्मुखे वर्तते। तस्य महाकाव्यस्य नाम अस्ति रामायणम्। एषः परिच्छेदः स्पष्टः वा, अवगतः वा? आम्। कोऽपि शब्दः अपरिचितः तर्हि चैट् बाक्स् मध्ये स्थापयितुं शक्नुवन्ति। अत्र वयं दृष्टवन्तः वाल्मीकेः शोकः अस्ति, सः श्लोकरूपेण आगतः। किन्तु किं सर्वाणि अपि काव्यानि शोकरूपाणि भवन्ति? शोकेन एव काव्यानाम् उत्पत्तिः भवति वा? न, तथा नास्ति। अग्रिमं परिच्छेदं पश्यामः। न केवलं शोकः, केवलं शोकः एव न, किन्तु प्रेम अपि काव्यस्य उपजीव्यं भवति। उपजीव्यम् इत्युक्ते काव्यस्य विषयः भवति। आधार बिंदुः, पाठ्य बिंदु यथा भवति, जब हम पाठ पढ़ते हैं तो एक पाठ्य बिंदु लेकर के पढ़ते हैं ना, तथा काव्य से यदा रचना भवति तस्य एकः विषयः भवति, उपजीव्यः, यस्य आधारेण तस्य काव्यस्य रचना भवति। तर्हि काव्यस्य उपजीव्यं सर्वदा शोकः एव न भवति, कुत्रचित् प्रेम विषयं स्वीकृत्य अपि काव्यानां रचना भवति। बहुषु महाकाव्येषु नायक नायिकानां प्रेमाणि वर्णितानि सन्ति। प्रेमाणि किं प्रातिपदिकम्? प्रेमन् प्रेमन् प्रेमः प्रेमस् प्रेमन् प्रातिपदिकम्। एकवचने किं, द्विवचने बहुवचने किं किं? प्रेमः प्रेमाणि प्रेमाणि पुनः वदतु सम्यक् उच्चैः। प्रेमः प्रेमणि प्रेमाणि। एकवचने प्रेमः विसर्गः भवति वा? न प्रेम नकारान्तस्य नकारस्य लोपः। प्रेम प्रेमणि प्रेमाणि, विसर्गः नास्ति। प्रेम प्रेमणि प्रेमाणि। नाम नामन् प्रातिपदिकं। नाम नामनि नामानि। कर्मन् कर्म कर्मणि कर्माणि। वर्म वर्मन् प्रातिपदिकं। वर्म वर्माणि वर्माणि वर्मणि वर्माणि। वर्माणि। सुन्दरं। वर्म वर्मणि वर्माणि। वर्म इत्युक्ते किम्?
कवच कवचं कवच। वर्म इत्युक्ते कवच। तादृश एव एकः इतोपि शब्दः अस्ति वर्त्म। वर्त्मन्। वर्त्मन् इत्युक्ते मार्गः। द्रवीभूताः स्वकीयपरिवेशेन जायमाना इत्युक्ते किम्? अत्र शब्दाः आगताः सन्ति, तेषामपि अहं समाधानं करोमि। जायमाना इत्युक्ते होते हुए। जायमाना इत्युक्ते होते हुए। किमस्ति वाक्यं? प्राप्तिः? समाजे जायमानाः घटनाः, समाज में होने वाली घटनाएं। प्रथमा एक वचनम जायमाना, जायमाना, जायमाने, जायमानाः। अत्र जायमानां, जायमाने, जायमानाः द्वितीया बहुवचन। होने वाली घटनाओं को समाजे घटमानाः, जायमानाः घटनाः सर्वे पश्यन्ति। स्पष्टम्? आं महोदय। आम्। स्वकीय परिवेशेन। महोदय वद। वर्तमान इत्युक्ते क्या बोला? वर्तमान इत्युक्ते लिखामि अहम् अत्र एतस्य समाधानं कृत्वा अहं लिखामि चैट् बॉक्स में। स्वकीय परिवेशेन। स्वकीय इत्युक्ते अपने, स्वस्य। परिवेश इत्युक्ते परितः यत् आवरणम् अस्ति, हमारे चारों ओर का जो वातावरण है या आसपास का जो माहौल जिसको हम बोलते हैं, आसपास का परिसर, अपने आसपास की घटनाओं से, अपने आसपास के परिमंडल से प्रभावित। हमारे आसपास ही बहुत कुछ चीजें हो जाती, छोटी छोटी चीजें। कभी कोई पशु पक्षी हमारे आसपास ऐसे होते हैं जो दुखित होते हैं, जिनको देख करके हमें कुछ नहीं होता है, लेकिन जो सहृदय कवि होते हैं वो बहुत जल्दी द्रवीभूत होते हैं। और द्रवीभूत होना मतलब दया से युक्त हो जाना, करुणा से युक्त हो जाना। और भृशम इत्युक्ते अत्यधिकम, बहु अधिकम। भृशम इति बहु अधिकम अर्थे। क्रौंच मिथुनम। क्रौंच मिथुनम नपुंसकलिंग। मिथुनम इत्युक्ते युगलम, जोड़ी। हाँ। वर्तमन इति शब्दस्य विषये अहं वदामि स्म। वर्तमन इत्युक्ते मार्गः। अत्र त हलन्त अस्ति। वर्तमन। वर्तमन इत्युक्ते मार्गः। अस्तु, अग्रे चलामः। काव्यस्य उपजीव्यं सर्वदा शोकः एव न भवति, बहुत्र प्रेम अपि भवति। एतानि प्रेमाणि आश्रित्य, प्रेमाणि स्वीकृत्य बहूनि काव्यानि रचितानि सन्ति। प्रेम काव्यानि सन्ति। बहुषु महाकाव्येषु नायक नायिकानां प्रेमाणि वर्णितानि सन्ति। मानवीय प्रेम्णा सह केवलं काव्ये मानवीय प्रेम स्नेह एतस्य वर्णनं न भवति। मानवीय प्रेम्णा सह, प्रेम शब्द से तृतीया विभक्ति, प्रेम्णा सह शब्दस्य योगे, विना शब्दस्य योगे का विभक्तिः भवति, स्मरन्ति खलु? तृतीया। तृतीया। प्रेम शब्द से तृतीया, प्रेम्णा। नाम शब्द से तृतीया, नाम्ना। अधुना वयं तृतीया विभक्तिं न पठामः, अतः केवलं डैवर्ट् करोमि, एवमेव संकेतं स्थापयामि। किन्तु सः शब्द अस्ति इति मनसि भवतु। मानवीय प्रेम अस्ति, तेन सह प्रकृति प्रेम अपि महाकवेः कालिदासस्य काव्यानाम् उपजीव्यः आसीत्, उपजीव्यम् आसीत्, विषयः आसीत्। कालिदासस्य ग्रन्थे केवलं नायक नायिकानां प्रेम एव नास्ति, किन्तु प्रकृति प्रेम
प्रेम्णः अपि वर्णनम् अस्ति। एते महाकवयः स्वकविकर्मणा एते महाकवयः स्वस्य कविकर्मद्वारा यत्र न गच्छति रविः तत्र गच्छति कविः। यत्र रविः गन्तुं न शक्नोति न प्राप्नोति तत्रापि कविः गच्छति कविः प्राप्नोति इत्येतादृशं वचः चरितार्थं कुर्वन्ति साकारं कुर्वन्ति चरितार्थयन्ति चरितार्थं कुर्वन्ति। चरितार्थ इत्युक्ते सार्थकं कुर्वन्ति। कवि यथा नाम अस्ति तथैव कार्यं भवति। कविः कः भवति? यत्र रविः न गच्छति तत्रापि कविः गच्छति। एतत् वचनं केवलं वचनमेव नास्ति किन्तु सार्थकम् अपि कुर्वन्ति। जिस घटना तक रवि की किरण सूर्य की किरण नहीं पहुंचती है बहु दूरतः अत्र पर्यन्तं किरणानि आगच्छन्ति किन्तु पुनरपि यत्र यत्र कवेः रवेः किरणं न गच्छति किरणानि न गच्छन्ति तत्रापि कवेः प्राप्तिः भवति कवेः गतिः भवति। एतत् वचनं ते स्वव्यवहारेण स्वकर्म द्वारा कर्मणा सार्थकं कुर्वन्ति चरितार्थं कुर्वन्ति। वस्तुतः कवि जगत् सामान्य जनानां जगतः भिन्नमेव भवति। अस्माकं सर्वेषाम् एकं जगत् भवति। अस्माकम् एकं सर्वेषां मित्रमण्डलं भवति व्यवहारः भवति किन्तु अस्माकं मण्डलात् अस्माकं जगतः कवेः जगत् भिन्नमेव भवति। कविः अस्माकं जगत् मध्ये न भ्रमति तस्य भिन्न एव कल्पनालोकः भवति सः तत्र एव विचरणं करोति। भवति वा एवं? वयं यत् यत् चिन्तयामः यत् यत् पश्यामः कविः तदेव भिन्न दृष्टि द्वारा चिन्तनं करोति पश्यति। भवति न वा? आम्। आम्। अतः वस्तुतः कवि जगत् अस्ति तत् सामान्य जनानां जगतः भिन्नमेव भवति भेदयुक्तं भवति। जगतः इति पंचमी विभक्तिः अस्ति। पृथक्करणम् अलग होना। कवयः स्व स्व जगतः ब्रह्माणः भवन्ति। कवेः जगत् यदि भिन्नम् अस्ति तर्हि यत्र यत्र जगत् भवति तत्र तत्र ब्रह्मापि आवश्यकः। सत्यं खलु? संसारे यत्र यत्र संसारः अस्ति विश्वम् अस्ति यत्र यत्र जगत् अस्ति तस्य जगतः एकः ब्रह्मा आवश्यकः भवति न वा? नियन्त्रकः रचयिता पालकः। आम्। तर्हि सः ब्रह्मा कः? तर्हि यस्य कवेः यादृशं जगत् अस्ति तस्य जगतः सः कविः एव ब्रह्मा भवति। अर्थात तस्य स्वस्य कल्पनालोकः भवति। तत्र किं निर्माणं करणीयं कल्पनालोके तत् निर्माणकार्यं सः कविः स्वयमेव करोति। एतत् जगत् अस्ति अस्माकम्। एतस्मिन् जगति ब्रह्मा कः भवति? सृष्टिकर्ता। यः संसारस्य रचनां कृतवान् सः यथा रचनां कृतवान् वयं बहु परिवर्तनं कर्तुं न शक्नुमः। वयं चिन्तयामः सूर्योदयः पूर्वदिशायां किमर्थं भवति? पश्चिमदिशायां भवतु तर्हि सम्भवति वा? न भवति वा? न सम्भवति। किन्तु यदि कविः काव्यं लेखितुम् इच्छति तर्हि सः पश्चिमदिशा मध्ये सूर्योदयं कारयितुं शक्नोति न वा? काव्यजगति आम्। तर्हि कविः स्वजगतः भिन्नः। हम चाहे तो सूर्य को ठंडा और चंद्र को गर्म कर सकते हैं क्या? न केवलं लेकिन कविः कर्तुं शक्नोति। कविः कर्तुं शक्नोति खलु? कवि जगति कर्तुं शक्नोति। कवि काव्य जगति सर्वं कर्तुं शक्नोति। अभी रात को भी वो जो है सूर्योदय कर सकते हैं और दिन में भी पूरे दिन बिना सूर्य के चंद्रोदय कर सकते हैं। तो कवि है जगत
ये कौन सी बला? ध्वनि नास्ति। ध्वनि नास्ति वा मम? न इदानीं महोदय, कम्पते इदानीं मध्ये। किम् अभवत्? हा, मम ध्वनिः अधुना आगच्छति वा? हाँ महोदय। न श्रूयते महोदय। ध्वनि अस्ति वा? न ध्वनि नागति, ध्वनि नास्ति। महोदय, ध्वनिः अस्ति वा? इदानीम् हरि ओम्। अस्ति। इदानीम् आम्। अस्ति। आम्, इदानीम् अस्ति आचार्य। आम्। अस्तु अस्तु। हा, तर्हि कवेः सामान्यजगतः अपेक्षया भिन्नं भवति। अन्यानि जगन्ति भवन्ति, जगन्ति, जगत्, जगति, जगन्ति, जगत्, जगति, जगन्ति। जगत् शब्द प्रथमा बहुवचनमस्ति जगन्ति। ते प्रजापतेः सम्पूर्णानि जगन्ति। अतः सम्पूर्णानि इति प्रथमा विभक्ति अपि संभवति, द्वितीया अपि संभवति, विभक्ति अपि संभवति। निर्णयम् अधुना न कुर्मः, वाक्यं पठित्वा कुर्मः। समावेशं कुर्वन्ति, समाविष्टं कुर्वन्ति। कुत्र समाविष्टं कुर्वन्ति? प्रजापतेः जगत् भवति। एकं जगत् न, प्रजापतेः बहूनि जगन्ति, सम्पूर्णानि अपि जगन्ति। किं कुर्वन्ति? स्वस्वशैल्या जगति समावेशयन्ति, समावेशित करते हैं कि संपूर्णानि जगन्ति, संपूर्ण जगतों को, सर्वान् संसारान्, द्वितीया बहुवचनं जगन्ति। प्रजापतेः जगन्ति स्वीकुर्वन्ति स्वस्य जगति समावेशं यथा इच्छन्ति तथा। प्रजापतिः सूर्यं निर्मितवान् प्रातः काले, किन्तु एषः किं करोति? कविः इच्छति न रात्रिकालस्य आवश्यकता अस्ति। सः स्वस्य जगति रात्रिकाले सूर्यस्य समावेशं करोति। वृक्षस्य मूलम् उपरि भवति वा अधः भवति? किन्तु कविः किं करोति? ऊर्ध्वम् अधः शाखम् अश्वत्थं प्राहुरव्ययम्। वृक्षं किं करोति? ऊर्ध्वमूलं दर्शयति। कविः कल्पनां कर्तुं शक्नोति, तर्हि स्व इच्छानुसारं तस्य मॉडिफिकेशन् करोति। प्रजापतेः जगत् अस्ति, तस्य जगतः कविः किं करोति?
नूतनं मॉडिफिकेशन करोति, मॉडिफाई करोति, स्वस्य इच्छानुसारं तस्य समायोजनं करोति, समावेशं करोति। एकः कविः सर्वे कवयः ते समावेशयन्ति, ते न केवलं भूतं वर्तमानं किन्तु भविष्यत् अपि सम्यक् जानन्ति। वयं वर्तमानकालमपि सम्यक् न जानीमः, भूतकाले अपि अस्माकं दोषाः भवन्ति, किन्तु ते भूतकालमपि जानन्ति, वर्तमानमपि जानन्ति, किन्तु भविष्यत् यत् आगतं नास्ति तद् अपि सम्यक् रूपेण जानन्ति, पश्यन्ति। अतः कविः किं करोति? सर्वे कवयः किं कुर्वन्ति? वर्तमानं सम्यक् जानन्ति, भूतकालमपि जानन्ति, भविष्यत् अपि जानन्ति। एतस्य नामेव क्रांतं पश्यति। क्रांत का मतलब जो आने वाली घटनाएं है उनको भी देखना, बीती हुई और वर्तमान में होने वाली सभी घटनाओं को देखना। देखना मतलब आंखों से ही नहीं, अपनी प्रतिभा से समझना और उनके अनुसार व्यवहार करना। इसी को कहते हैं क्रांतदर्शित्व। इस तरह देखने के कारण, पहचानने के कारण, समझने के कारण ही कवि को क्रांतदर्शी कहा जाता है। और वो एक कवि नहीं, सर्वे कवयः क्रांतदर्शिनः भवन्ति। कवि ही क्रांतदर्शी भवति, कवि क्रांतदर्शिनौ भवतः, सर्वे कवयः क्रांतदर्शिनः भवन्ति। ते वर्तमानं भूतं भविष्यत् सर्वमपि सम्यक् पश्यन्ति, सम्यक् जानन्ति। अतएव सुष्ठु खलु उच्यते, सम्यक् एव उच्यते, सत्यम एव उच्यते, कथितम् अस्ति। सम्यक् एव किं कथितम् अस्ति? कवयः क्रांतदर्शिनः भवन्ति इति। अत्र सुभाषितानि सन्ति, वयम् आगामी वर्गे स्वीकुर्मः। भवन्तः एतानि सुभाषितानि पठित्वा आगच्छन्तु। अद्य एकवारं वयम् एतानि सुभाषितानि शृणुमः। कः पठिष्यति एतानि सुभाषितानि लयेन? प्राप्तिः अस्ति वा? श्वेता महोदय, भवती पठति वा एतानि सुभाषितानि? पढ़ू सर सीता भाई। एक मिनिट, श्वेता महोदय पठति तर्हि लयः आवश्यकः अत्र वदामि। श्वेता महोदय, वदामि महोदय? आम् वदामि। आमां वदतु। कवीनां मानसं नौमि तरन्ति प्रतिभाम्भसि, यत्र हंसवयांसीव भुवनानि चतुर्दश। नरत्वं दुर्लभं लोके विद्या तत्र सुदुर्लभा, कवित्वं दुर्लभं तत्र शक्तिस्तत्र सुदुर्लभा। मानिषाद प्रतिष्ठात्वम् अगमः शाश्वती समाः, यत्क्रौञ्च मिथुनादेकम् अवधि कामोहितम्, अवधि काममोहितम्। पुनः एकवारं वदामि। मानिषाद प्रतिष्ठान्त्वम् अगमः शाश्वती समाः, यत्क्रौञ्च मिथुनादेकम् अवधि काममोहितम्। अपारे काव्य संसारे कविरेव प्रजापतिः, यथास्मै रोचते विश्वम् तथेदं परिवर्तते। जयन्ति ते
जयन्ति ते सुकृतिनो रस सिद्धाः कवीश्वराः नास्ति येषां यशः काये जरामरणजं भयम् यानेव शब्दान् वयमालपामो यानेव शब्दान् वयमुल्लिखामः तैरेव विन्यासविशेषभव्यैः सम्मोहयन्ते कवयो जगन्ति। सुन्दरम्, उत्तमम्। तृतीयः श्लोकः अस्ति रामायणस्य रचनायाः मूलकारणम्। मा निषाद प्रतिष्ठां त्व। अत्र त्वम् इति शब्दः अस्ति, अर्थं कुर्मः तदा शब्दं भिन्नं पठामः। श्लोकसमये वयं तथापि पठितुं शक्नुमः। मा निषाद प्रतिष्ठां त्व मगमः शाश्वती समाः। मगमः म इति अत्र स्वीकुर्मः। पढ़ते समय जैसा लिखा है वैसा ही हम पढ़ेंगे। आम महोदय। यत् क्रौंच मिथुनादेक, अर्थ करते समय एकम इति भिन्नं कुर्मः, किन्तु श्लोक समय यत् क्रौंच मिथुनादेक मवतीः काममोहितम्। अन्यत् सम्यक् अस्ति। चतुर्थ श्लोक पंचमे श्लोके अस्ति जयन्ति ते सुकृतिनो, अत्र पर्यन्तम् रससिद्धाः कवीश्वराः नास्ति येषां यशः काये जरामरणजं भयम्। सुन्दर। प्राप्तिः पठति वा एकवारम्? आं महोदय। पठतु। कवीनां मानसं नौमि तरन्ति प्रतिभाभासि यत्र हंसवयांसीव भुवनानि चतुर्दश नरत्वं दुर्लभं लोके विद्या तत्र सुदुर्लभा कवित्वं दुर्लभं तत्र शक्तिस्तत्र सुदुर्लभा मा निषाद प्रतिष्ठान्त्व मगमः शाश्वतीः समाः यत्क्रौच मिथुनादेक मवधीः काममोहितम् अपारे काव्यसंसारे कविरेव प्रजापतिः थास्मै रोटे विश्वं तथेदं परिवर्तते जयन्ति ते सुकृतिनो रससिद्धाः कवीश्वराः नास्ति येषां यशः काये जरामरणजं भयम् यानेव शब्दान् वयमालपामो यानेव शब्दान् वयमुल्लिखामः तैरेव विन्यासैः सम्मोहयन्ते कवयो जगन्ति। समीचीनं, सुन्दरम्। एवं प्रकारेण अद्यतनः पाठः अत्र सम्पन्नः भवति। एतानि सुभाषितानि वयं सर्वे अपि एकवारं गृहे पठितुम् अभ्यासं कुर्मः। श्वः अहम् आगामिवर्गे भवतः सर्वान् पृच्छामि। अन्येषाम् अपि अत्र उच्चारणस्य अभ्यासः भविष्यति, अवसरः भविष्यति। अतः सर्वे अपि पठन्तु एतानि सुभाषितानि। कमपि पृच्छामि एतत् सुभाषितं वदतु, तत् सुभाषितं वदतु। अन्तिमसुभाषितस्य लयः भिन्नः अस्ति, अन्येषां छन्दः समानम् अस्ति, अतः लयः अपि समानः अस्ति। पाठे कोऽपि अपरिचितः शब्दः अस्ति तर्हि अर्थं प्रष्टुं शक्नुवन्ति। सुभाषितानाम् अर्थमपि वयं श्वः आगामिवर्गे स्वीकुर्मः। अस्ति वा अत्र पाठसम्बन्धी कोऽपि प्रश्नः?
शब्दः अपरिचितः अस्ति, अर्थः न अवगतः। तर्हि शान्तिमन्त्रेण वयं वर्गस्य सम्पूर्तिं कुर्मः। सम्यक् उपविशामः। ॐ सर्वे भवन्तु सुखिनः। मिलित्वा ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। सर्वेभ्यो नमः। सभी को सादर नमस्ते। शुभ संध्या, शुभ रात्रि। पुनर्मिलामः। नमो नमः। धन्यवादः। नमो नमः।